ओ गंगणपत्यय नम आषाढी विनायकचतुर्थीच्या निमित्ताने श्रीगणेश श्री सा पाठवशा वाचला श्रवण करूया नमस्ते शस्त्रराजाय शस्त्र नाना नानाशस्त्राणी शस्त्रेश तदाधारानी तै नम प्रलयानल स्वूपधर ते नम अनंत भास्करामी तेजसे दृश्यादृश्यमयादर्पहराय ते धर्मसंस्थापनार्थाय नानारूपधराय च साक्षात् गजाननस्यैव यद्वीर्यं नियतात्मकं तदेव त्वं महाशस्त्रं किं ते स्तौमि नमो नमः शरनागतपालाय सदा स्वानन्दसंस्थितः रक्ष परशोते नमो नमः नमस्ते गजवक्त्राय नानासिद्धिप्रदायिने बुद्धिचालकवेशाय ब्रह्मणे वै नमो नमः हैरम्बाय सदा स्वानन्दवासिने महात्मने परात्परतरायैव विघ्नेशाय नमो नमः सुरासुरप्रियकर सुरासुरमयाय ते लोभयुक्तान् विधर्मस्थान्नाशनाय नमो नमः देवानां पालकायैव दैत्यानां रक्षकाय ते देवर्षां दर्पहन्ते वै गणेशाय नमो नमः लम्बोदराय देवेश दैत्येश मूषकध्वज दये च सर्वेषाम् आदिरूपाय ते नमः आदिमध्यन्तहीनायादिमध्यन्तस्वरूपिणे ब्रह्मेशाय महेशानां पालकाय नमो नमः ब्रह्मव्यब्रह्मदात्रे च सदा शान्तिधराय ते शान्तिनां शान्तिरूपाय नमो योगाय वै नमः